ओम नमो भगवते वासुदेवाय। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विजये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदान्विततरच्चार्तेषु विघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिको भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितीर्षितां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरि यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः स्वाङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं यद्विदुःसुरा असुरगुणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परब्रह्म भासतां मम। भूतैर्महद्भिर्ययिमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीहरे नमः। अथ षोडशोऽध्यायः। श्रीशुक उवाच अथ देवर्षिराजन् सम्भरेदं नृपात्मजं दर्शयित्वेति होवाच ज्ञादीनामशुजोषतां। नारद उवाच जीवात्मन् पश्य भद्रं ते मातरं पितरं च ते सुहृदो बान्धवास्तप्ताः शुजा त्वल्कृतया भृशं कळेबरं स्वमाविश्य शेषमायुः सुहृद्रुतः भुङ्क्ष्व भोगान् पितृप्रत्तान् अधितिष्ठत् नृपासनं। जीव उवाच कस्मिन् जन्मन्यमी मह्यं पितरो मातरो भवन् कर्मभिर्भ्राम्यमाणस्य देवतिर्यज्ञरोनिषु बन्धुज्ञातिर्मध्यस्थम् इन्द्रोदासीनविद्विषः सर्व एव हि सर्वेषां भवन्ति क्रशमोमिदः यदा वस्तूनि पण्यानि हेमादीनि ततस्ततः पर्यडन्ति नरेष्वेषं जीवो योनिषु कर्तृषु नित्यस्यार्थस्य सम्बन्धो ह्यनित्यो दृश्यते नृषु यावद्यस्य हि सम्बन्धो ममत्वं तावदेव हि एवं यो निगतो जीवः स नित्यो निरङ्कृतः यावद्यत्रोपलभ्येत तावस्त्वत्वं हि तस्य तत् एष नित्यो व्ययः सूक्ष्म एष सर्वाश्रयस्वदृक् आत्ममाया गुणैर्विश्वम् आत्मानं सृजति प्रभुः न ह्यस्यादिप्रियः कश्चिन् अप्रियः स्वपरो विवा एक सर्वधियां द्रष्टा कर्त्यूनां गुणदोषयोः न दत्त आत्मा हि गुणं न दोषं न क्रियाफलम् उदासीनवदासीनः परावरद्रीश्वरः। श्रीशुक उवाच इत्युदीर्य गतो जीवो ज्ञातयस्तस्य ते तदा विस्मिता मुमुचो शोकं चित्त्वात्मस्नेहसङ्कृलां शृङ्खलां निहृत्य ज्ञातयो ज्ञातेर्देहं कृत्वोचिता क्रियाः तत्त्वत्त्यजुर्दृस्त्यजं स्नेहं शोकमोकभयार्तिदं बालज्ञो व्रीडितास्तत्र बालहत्या हतप्रभाः बालहत्या व्रतं चेरुर्ब्राह्मणैर्निरूपितम् यमुनायां महाराज स्मरन्त्यो द्विजभाषितं स युद्धं परिबुद्धात्मा चित्रकेतुर्द्विजोक्तिभिः गृहान्तः कुपान् निष्क्रान्तः सरपङ्गादिवद्विपः कालिन्द्यां विधिवत् स्नात्वा कृतः पुण्यजलक्रियः
मौनेन संयद प्राणो ब्रह्मपुत्र भवन्दद अदत्तस्मै प्रपन्नाय भक्ताय प्रयतात्मने भगवान् नारद प्रीदो विद्यामेधामुवाचः ॐ नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रत्युज्ञाय निरुद्धाय नम संघर्षणाय च नमो विज्ञानमात्राय परमानन्दमूर्तये आत्मारामाय शान्ताय निवृतद्वैतदृष्टये आत्मानन्दानुभूत्यैव न्यस्तशक्त्युर्मये नमः ऋषिकेशाय महदे नमस्ते विश्वमूर्तये वजस्योपरते प्राप्य य एको मनसा सह अनामरूपश्चिन्मात्राः सौम्यानः सदसत्परः यस्मिन्निदं यदच्छेदं तिष्ठत्यप्येदि जायते मृण्मयेष्विवमृज्जाति तस्मै ते ब्रह्मणे नमः यन्न स्पृशन्ति न विदुर्मनोबुद्धीन्द्रियासवः अन्तर्बहिश्च विददं व्योमतन्नतोऽस्म्यहं देहेन्द्रियप्राणमनोदिव्योमि यदंशविद्या प्रचरन्ति कर्मसु नैवान्यदालोकमिवाप्रदत्तं स्थानेषु तद्द्रष्टपदेशमदीयति ओम नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपदये सकलसात्वत परिवृड निगर कर कमल कुट्मलोपलालित चरणारविन्द युगल परम परमेष्टि नमस्ते श्रीशुकवाच भक्तायैतां प्रपन्नाय विद्यामादिश्य नारदः ययावङ्गिरसा सागं धाम स्वायम्भुवं प्रभो चित्रकेतुस्तु विद्यां तां यदा नारद भाषितां धारयामास सप्ताहम् अभक्षस्सु समाहितः ततश्च सप्तरात्रान्ते विद्यया धार्यमाणया विद्याधराधिपत्यं च लेभे प्रतिहतं नृपः तदक्कदिप्पयाकोभिर्विद्ययेदमनोगतिः जगामदेवदेवस्य शेषस्य चरणान्तिकं मृणालगौरं शिदिवाससंस्फुरत् किरीटकेयूरगडित्रकङ्कणं प्रसन्नभक्त्रारुणलोचनं व्रतं ददर्श सिद्धेश्वरमण्डलै प्रभुं तदर्शनध्वस्तसमस्तकिल्बिषः स्वच्छामलान्तकरुणोऽव्ययान्मुनिः प्रवृद्धभक्त्या प्रणयाश्रुलोचनः प्रहृष्टरोमा नमदादिपूरुषं स उत्तमश्लोकपदाब्जविष्टरं प्रेमाश्रूलेषु शैरूपमेहयुन्मुहुः प्रेमोपराधिर्घिरवर्णनिर्गमो नैवाशकत्तं प्रमडीदितुं चिरं ततः समादाय मनो मनीषया बभाषये तत्प्रतिलब्धवागसौ नियस्य नियम्य सर्वेन्द्रियबाह्यवर्तनं जगद्गुरुं सात्वतशास्त्रविग्रहं चित्रकेतुरुवाच अजिदज्जितः सममदिभिः साधुभिर्भवान् जिदात्मभिर्भवदा विजिदात्तेऽपि च भजदा आकार्णात्मनां य आत्मदो कीर्तिकरुणः तव विभवः खलु भगवन् जगदुदयस्थितिदलादिनी विश्वसृजस्तेकं शांसा सत्रमृषा स्पर्धते पृथगभिभत्या परमाणु परममहदो त्वमाद्यन्तान्तरवर्ती त्रयविदुरगाम् अदान्तवेदोदि च सत्त्वानां यद्ध्रुवं तदेवान्तराळेभिः छिन्द्यादिभिरेष किलावृतः सप्तभिर्दशगुणोत्तरैरान्तकोशः यत्र पदत्यनुकल्पः सहाण्डकोटिकोटिभिस्तदनन्द विषयत्रिशो नरपशवो स य उपासते विभूतिर्न परतवाम् तेषामाशिष ईश तदनु विनश्यन्ति यदा राजकुलं कामधियस्त्वयि रचिता न परमरोहन्ति यदा करं भविबीजानि ज्ञानात्मन्यगुणमये गुणगणदोऽस्य द्वन्द्वजालानि चिदमचिदत्तदा भवदा यदा भागवतं धर्ममनवद्यं निष्किञ्चनामे ये मुनय आत्मा रामायमुपासते पवर्गाय विषममतिर्न यत्र नृणां त्वमहमिति मम तवेदि च नद्यन्यत्र विषमधियाजितयो यगः सभ्यविशुद्धक्षयिष्णुधर्मबहुलः कक्षेमो निजपरयोः कियानर्थस्वपरद्रुहा धर्मेण स्वद्रोहा तव कोपः परः सम्पीडया च तदा धर्मः न व्यभिचरति तवेक्षा यया ह्यभिहितो भागवतो धर्मः स्थिरच्चरत्सत्त्वकदम्बेहि अपृथग्धियो यमुपासते त्वार्यायाम् न हि भगवन्न खडितमिदं
तद्वर्षनान्द्रनामखिलपापक्षयः यन्नामसकृच्छ्रवणाद् पुल्कलसोऽभिविमच्यते संसारात् अद भगवन् वयमधुना त्वदवलोकपरिमृष्टाशयमालाः सुरऋषिणा यदुदिदं तावकेन कथमन्यदा भवति विदितमनन्दः समस्तं तव जगदात्मनो जनैरिहाचरितं विज्ञाप्यं परमगुरो कियदव सविदौरिवा कद्योतदैः नमस्तुभ्यं भगवते सकलजगत्स्थितिलयो दशेयेशाय दुरवसितात्मगतये कुयोगिनां दिदा परमहंसाय यं वैश्वसन्दमनुविश्वसृजस्वसन्धि यं चेकिदातमनमनुचित्तय उच्चगन्धि भूमण्डलं सर्षपायदि यस्य मूर्ध्नि तस्मै नमो भगवतेस्तु सहस्रमूर्ध्ने श्रीशुक उवाच संस्तुतो भगवानेवमनन्दस्तमभाषद विद्याधरपदिं प्रीतचित्रकेतुं कुरुद्विह श्रीभगवानुवाच यन्नारदाङ्गिरोऽभ्यां ते व्याहृतं मेनुशासनं संसिद्धोऽसि तया राजन् विद्यया दर्शना च मे अहं वै सर्वभूतानि भूतात्मा भूतभावनः शब्दब्रह्म परं ब्रह्म ममोभे शाश्वती तनु लोके विततमात्मानं लोकं चात्मनि सन्ददम् उभयं च मया व्याप्तं मयि चैवोभयं कृतं यदा सुषुप्तपरो पुरुषो विश्वं पश्यति चात्मनि आत्मानमेकदेशस्थं मन्यते स्वप्न उत्थितः एवं जागरणादीनि जीवस्थानानि चात्मनः मायामात्राणि विज्ञाय तद्द्रष्टारं परं स्मरेत् येन प्रसुप्तपूरुषः स्वापं वेदात्मनस्तदा सुखं च निर्गुणं ब्रह्म तमात्मानमवेहिम्याम् उभयं स्मरद पुंसः प्रस्वापप्रतिबोधयोः अन्वेदि व्यतिरिच्येद तज्ज्ञानं ब्रह्म तत्परं यदेतस्त्विमृस्मृतं पुंसो मद्भावं भिन्नमात्मनः ततः संसारयेदस्य देहादेहो मृदेर्मृदिः लद्वेगमानुषं योनिं ज्ञानविज्ञानसम्भवाम् आत्मानं यो न मद्बुध्येद न क्वचित्तमाप्नुयात् स्मृदेहायां परिक्लेशं ततः फलविपर्ययम् अभयं चाप्यनीहायां सङ्कल्पाद्विरमेत्वकविः सुखाय दुःखमोक्षाय कुर्वादेदम्बदी क्रियाः ततो निर्वृत्तिरप्राप्तिर्दुःखस्य च सुखस्य च एवं विपर्ययं बुद्ध्वा नृणां विज्ञाभिमानिनाम् आत्मज्ञश्च गतिं सूक्ष्मां स्थानत्रयविलक्षणां दृष्टश्रुताभिमात्राभिर्निर्मुक्तस्वेन चेजसा ज्ञानविज्ञानसन्तुष्टो मद्भक्तः पुरुषो भवेत् एतावानेव मनुजैर्योर्गणैः पुनर्बुद्धिभिः स्वार्थसर्वात्मना ज्ञेयो यत्परामैकदर्शनं त्वमेतच्छेचया राजन् अप्रमत्तो भजो मम ज्ञानविज्ञानसम्पन्नो धारयन्नाशु सिद्ध्यसि श्रीशुक उवाच आश्वास्य भगवानित्थं चित्रकेतुं जगद्गुरुः पश्यतस्तस्य विश्वात्मा ततश्चान्तर्ददे हरिः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतो परमार्थदर्शनं नाम षोडशोऽध्यायः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द थैंक यू।